नमो नमः। कक्षा प्रवेशिका काव्य कौमुदी द्वितीय भाग। नवमा पाठ है काष्ठ भ्रष्ट कच्छप कथा। चतुर्थ भाग अद्य वयं पठा गद्यांशस्य एकवारं वाचनं कुर्मः। सर्वे ध्यानेन शृण्वन्तु। तथा अनुष्ठिते गच्छता कम्बुग्रीवेण अधोभागे व्यवस्थितं किञ्चित् पुरम् आलोकितं। तत्र ये पौरा स्ते तं तथा नीयमानं विलोक्य सविस्मयम् इदं मूचु। अहो चक्राकारं किमपि पक्षिभ्यां नीयते। पश्यत पश्यत। अथ तेषां कोलाहलम् आकर्ण्य कम्बुग्रीव आह, भो किमेष कोलाहलः इति वक्तुमना अर्धोक्ते पतितः पौरे खण्डसः कृतश्च। अस्मिन् गद्यांशे कम्बुग्रीव नाम कच्छपः अत्र अस्मिन् गद्यांशे पूर्वोक्त योजनानुसारेण ते अन्यत् सरोवरं प्रति गच्छन्तं का स्थिति भवति इति वर्णनम् अस्मिन् गद्यांशे अस्ति। व्याख्या कुर्मः। तथा अनुष्ठिते, तथा अर्थात तेन प्रकारेण, केन प्रकारेण लघु काष्ठखंडे कच्छपेन दन्ते गृहीते सति, अर्थात पूर्वे योजनानुसारेण काष्ठखंडे कम्बुग्रीव दन्ते गृहीते सति गच्छता व्रजता कम्बुग्रीवेण एतन्नामकेन कच्छपेन अधोभाग व्यवस्थितं निम्न स्थितिं किंचिद किमपि पुरं नगरम् आलोकितं दृष्टं। तत्र तस्मिन् नगरे ये पौरा ये नागरिकाः ते तम अर्थात कच्छपं तथा तेन प्रकारेण आकाशमार्गे नीयमानं हरन्तं विलोक्य दृष्ट्वा सविस्मयम् आश्चर्यान्वितम् इदम् इत्थं प्रकारेण ऊचु आहु। किमुचु? अहो आश्चर्यार्थे अव्ययम् अस्ति। ते नागरिकाः वदन्ति मार्गे तं दृष्ट्वा यत् अहो चक्राकारं किमपि पक्षिभ्यां नीयते। चक्राकारम् अर्थात वर्तुलाकृतिं किमपि किंचित पक्षिभ्यां खगाभ्यां द्विवचने खगाभ्यां नीयते ह्रियते। अतः पश्यत् पश्यत् अवलोकयः अवलोकय। अथ अनन्तरं तेषां पुरवासिनां कोलाहलं शब्दध्वनिम् आकर्ण्य श्रुत्वा कम्बुग्रीव
स कच्छपः यः लघुकाष्ठखण्डे तन्ते गृहीते सः कच्छपः आह उवाच किमुवाच भो किमेषः कोलाहलः इति अर्थात अरे एष किमर्थं कोलाहलः शब्दनादः इति इत्थम् वक्तुमना कथयितुम् अर्धोक्ते अर्ध उक्ते अर्थात अर्धवचनं तु उक्तवान् सः यतोहि अर्धवचनानन्तरं तस्य पतनं भवति अतः अर्धवचनम् एव कथितः स पतितः पतनं प्राप्तवान् अर्थात सः लघुकाष्ठं त्यक्त्वा अधो पतति स्म पौरे नागरिके खण्डशः खण्डखण्डं कृतं विहितस्य अर्थात अधोमार्गे ये जना आसन् तत्र ते कच्छपस्य खण्डखण्डं कृतम् अतः अस्मिन् गद्यांशे कच्छपः वाचाल कारणात् सः स्व मित्र उक्तिं न गणयति पुनः मौनं न धारयति अतः सः पतनं प्राप्नोति एवं च तस्य विनाशः अभवत् अतः मित्राणां वचनं कदापि न त्याज्यम् अवगतम् एवं प्रकारेण तस्य कच्छपस्य पतनं जातम् अस्मिन् गद्यांशे ये व्याकरण पदानि सन्ति तेषामपि चर्चा कुर्मः समास पश्यन्तु चक्राकार चक्रम इव आकारः अर्थात चक्राकारः तम कर्मधारय समासः अत्र आकारः चक्रम इव अतः अत्र कर्मधारय समासः कम्बुग्रीवः कम्बुवत् ग्रीवा यस्य सः कः कम्बुग्रीवः एतन्नाम कच्छपः अस्मिन् बहुव्री समास अर्धोक्तः अर्धम उक्त अर्धोक्तः अर्धम उक्तस्य अर्धोक्तः षष्ठी तत्पुरुष संधि विच्छेदः पौरास्ति पौराः धन्ति अत्र सकारस्य विसर्गे प्राप्ते विसर्ग संधि अस्ति सत्व संधि चक्राकारं चक्र धन आकारम् अकार आकारस्य संयोगेन दीर्घ आ भवति अकः सवर्णे दीर्घ इति सूत्रेण अर्धोक्तः अर्ध धन उक्तः अत्र गुणसन्धिरस्ति अकारस्य
उकारस्य संयोगेन ओ इति गुणः भवति। तथा अनुष्ठिते तथा धन अनुष्ठितः आकार अनन्तरम् अकारस्य संयोगेन दीर्घ आकार आगच्छति। प्रकृति प्रत्यय गच्छता गम धातु सत्री प्रत्यय टा इति आदेशे गच्छता। व्यवस्थितम वि उपसर्ग पूर्वक अव उपसर्ग स्था धातु क्त प्रत्यय व्यवस्थितम इति। पौरा पुरुषब्दात् अण प्रत्यय जस् विभक्तौ पौरः इति। नियमानं नी धातो यक प्रत्यय सानच प्रत्यय अमी नीयमान इति अत्र नम लिखितमस्ति। नीयमान इति पदम भवति। आकर्ण्य अत्र आंग उपसर्ग कर्ण धातु ल्यप प्रत्यय आकर्ण्य इति शब्दम निष्पद्यते। अन्ते एकवारं तस्य हिंदी भाषायामपि लकड़ी के टुकड़े को पकड़कर ले जाते हुए कम्बुग्रीव ने नीचे के भाग में स्थित किसी नगर को देखा। उस नगर में जो नागरिक थे उन्होंने इस प्रकार ले जाते हुए देखकर आश्चर्य से बोले, अरे कोई गोलाकार आकृति पक्षियों को ले जा रही है, देखो देखो। इस प्रकार उनके कोलाहल को सुनकर कम्बुग्रीव बोला, अरे यह शोरगुल किसका है? ऐसा बोलने के लिए आधे ही वचन कहे जाने पर वह गिर गया। नागरिकों ने उसके टुकड़े टुकड़े कर दिए। एवं प्रकारेण अस्य हिंदी भाषायां भावार्थो भवति। नमो नमः। पुनर्मिलामः अग्रिमायां कक्षायाम्।